सर्गस्थितिप्रलयकारणमादिदेवं विश्वेश्वरं विदितविश्वमनोभिरामं संसाररोगहरणौषधमद्वितीयं प्रातर्भजामि शिवमेकमनन्तमाद्यं वेदान्तवेद्यमनघं पुरुषं महान्तं नामादिवेदरहितं षड्भावशून्यं संसाररोगहरणौषधमद्वितीयं प्रातः समुत्थाय शिवं विचिन्त्य श्लोकत्रयं येन दिनं पठन्ति ते दुःखजातं बहुजन्म सञ्चितं हित्वा पदं यान्ति तदेव शम्भोः। वन्दे सर्वजगद्विहारमतुलं वन्दे करित्वद्धरं वन्दे देवशिखामणिं शिखिनिभं वन्दे हरेर्वल्लभं वन्दे पर्वतकन्यकार्ध वपुषं वन्दे परं चिन्मयम् वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं वन्दे व्योमसभापतिं नटपतिं वन्देऽर्करं तापहं वन्दे निर्मलमादिभूतमनिशं वन्दे मखध्वंसिनं वन्दे नित्यमजेन्द्रजाप्रियकरं वन्देति शान्ताकृतिं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् विशिखं वन्दे त्रिवाजिनं वन्दे शैलशरासनं फणिगुणं वन्दे धितुनीरकं वन्दे पद्मजसारथिं पुरहरं वन्दे महाभैरवं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् वन्दे पञ्चमुखाम्बुजं त्रिनयनं वन्दे ललाटेक्षणं वन्दे व्योमकचं जटासुमुकुटं वन्दे जगङ्गाधरं वन्दे मारहरं त्रिपुण्ड्रनिटलं वन्देष्टमूर्त्यात्मकं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् वन्दे राजितपर्वताग्रनिलयं वन्दे सुराधीश्वरं वन्दे निर्गुणमप्रमेयममलं वन्दे यमद्वेषं वन्दे कुण्डलिराजकङ्कणधरं वन्दे सहस्राननं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् वन्देऽनन्तरविप्रकाशमगुणं वन्देऽन्धकस्यान्तकं वन्दे पद्मजविष्णुगर्वकुलिशं वन्दे दयाम्भोनिधिं वन्दे चित्सभमीश्वरं सुरनुतं वन्दे त्रिमूर्त्यात्मकं वन्दे। మీకు ఎప్పుడైనా ఇలాంటి ప్రాబ్లం వచ్చినప్పుడు పొద్దునే చెప్పేస్తానండి, తను వచ్చేస్తుంది, అయిపోతుంది ప్రాబ్లమే. वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं वन्दे पस्मृतिशिक्षकं विषहरं वन्दे मृडन्धुजटिं वन्दे विप्रवरैः सुपूजितपदं वन्दे भवोत्तारकं वन्दे धर्ममुखार्धदं श्रुतिनितं वन्दे गुरूणां गुरुं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। शार्दूलाङ्घ्रिमहर्षिणा विरचितं संकीर्तये द्वन्द्वनस्तोत्रं तद्गतनामभिर्यजितयः शम्भुं सभायापतिं सन्ध्यासु प्रतिवासरं दुनियतो धर्मादिसत्सम्पदा लब्धे हिन्दुकलाधरस्य सचिवो भूत्वा स च क्रीडति। नमः शिवाभ्यां नवयौवनाभ्यां परास्पराश्लिष्टवबुद्धराभ्यां नागेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां
नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चिविष्टिन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैः वन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्याम् नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्याम् कलिनाशनाभ्याम् कङ्काळकल्याणवपुर्धराभ्याम् कैलासशैलस्थितदेवताभ्याम् नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां पठन्दादजकर्णरो यः स सर्वसौभाग्यफलान्ते शतायुरन्ते शिवलोकमेति शतायुरन्ते शिवलोकमेति भगवति भवलीला मौलिमाले तवम्बः कणमणुपरिमाणं प्राणिनो ये स्पृशन्ति अमरनगरनारी चामरग्राहणीनां विगतकलितलङ्कान्ताङ्कमङ्के लुठन्ति ब्रह्माण्डं खण्डयन्ति हरशिरसि जटावल्लिमुल्लासयन्ति स्वर्लोकादापतन्ति कनकगिरिगुहागण्ड शैलात् स्खलन्ति शोणीपृष्ठे लुठन्ति दुरितजयचमो निर्भरं भक्तुयन्ति पाथोतिं पूरयन्ति सुरनगरिन सुरनगरसरित्पावनीन पुनातु मज्जन्मातङ्गकुम्भच्युतमदमदिरामोदमत्तालिजालम् स्नानैः सिद्धाङ्गनानाङ्कुचयुगविगलसत्कुङ्कुमासङ्गसिङ्गम् सायं प्रातर्मुनीनां कुशकुशमचैश्चन्नतीरस्तनीरम् पायान्नो गाङ्गमम्बःकरिकरमकराक्रान्तरम् अस्तरङ्गम् आदावादिपितामहस्य नियमव्यापारपत्रे जलम् पश्चात्पन्नगशायिनो भगवतः पादोदकं पावनम् भूयस्यम्भुजटा विभूषणमनिर्जन्हार्महर्षेर्यं कन्याकल्मषनाशिनी भगवती भागीरथी पातु माम् शैलेन्द्रादवतारिणी निजले मज्जज्जनोत्तारिणी पारावारविहारिणी भवभयश्रेणी समुत्सारिणी शेषाहेरणुकारिणी हरशिरोवल्ली दडाकारिणी काशीप्रान्तविहारिणी विजयते गङ्गामनोहारिणी कुतो वीची वीचिस्तव यदि गतालोचनपथम् त्वमापीता पीताम्बुरपुरनिवासं वितरसि तदुत्सङ्गे गङ्गे पतति यदि कायस्तम्भृताम् तदा मातः स्यातक्रतवपदलाभोऽप्यतिरघुः भगवति तव तीरे नीरमात्रास्यनोऽहम् विगतविषयतृष्णकृष्णमाराधयामि
सकल कलुषभंगे स्वर्ग सोपान संगे तरलतर तरंगे देवी गंगे प्रसीदा मातध्यान्न विशंभु संगमिलिते मौलौ निधायाञ्जलिं त्वत्तीरे वपुषोऽवसान समये नारायणाङ्घ्रिद्वयं सानन्दं स्मरतो भविष्यति मम प्राणप्रयाणोत्सवे भूयाद्भक्तिरविच्युता हरिहराद्वैतात्मिका शाश्वती गंगाष्टकमिदं पुण्यं यः पठेत् प्रयतो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्याळयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमन्तशून्यमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे मुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थिरं समस्तलोकनिग्रहं निक्वनन्मनोज्ञहेम किङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं तधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णकेशपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतन्निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रभीषणभूषणम् काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्प्रभुं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां रत्नसानुशरासनं व्रजताद्रिशृङ्गनिकेतनं सिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मत्तवारणमुख्यपद्मचर्मकृतोत्तरीयमनोहरं पङ्कजासनपद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्गसीकरसिक्तशोभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरं
अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् फाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकलेवरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः यक्षराजसखं वगाक्षहरं भुजङ्गविभूषणम् शैलराजसुता परिष्कृतचारुवामकळेबरम् शैलनीलगणं परश्वतधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः देशजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिमफलप्रदं सकलाघसङ्घनिवर्पणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायकं पुनरेव पालनतत्परं समरं तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूधसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमच्चिदं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमुत्तमं सोमवारिनभोहुताशन सोमपाद्यखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मृत्युभीतमृकण्डसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः चाम्पेय गौराब्ध शरीरकायै कर्पूर गौराब्ध शरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय विशालनीलोत्पललोचनायै विकासपङ्खेरुहलोचनाय समेक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय मन्दारमाला कलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय कस्तूरिका कुङ्कुमचर्चितायै चितारजपुञ्जविचर्चिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय जनकणकङ्कणनूपुरायै पादाब्जराजध्वनिनूपुराय हेमाङ्गदायै भुजङ्गदाय नमः शिवायै च नमः शिवाय लम्बोदरश्यामलकुन्तरायै तटिप्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय एतत्पठेदष्टकमिष्टतयो भक्त्या समान्यो दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात्मदाचास्य समस्तसिद्धिः
డిస్టర్బెన్స్ అవుతుంది. पंचांगरुद्राणां ओंकारमंत्रसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः. नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढानकाराय नमो नमः. ओ नमो भगवते रुद्राय. ओं भूर्भुवः स्वः. ओं नमस्ते रुद्रमन्यवौतो देशवे नमः. नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः. यातैषु शिवतमा शिवं बभूव ते धनुः शिवाशरव्या यातवतया नो रुद्रमृडय. ओं नमो भगवते रुद्राय. नमो पूर्वांगरुद्राय नमः. महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः. ओं भूर्भुवः स्वः. ओं मं निधनपतये नमः. निधनपदान्तिकाय नमः. ऊर्ध्वाय नमः. ऊर्ध्वलिङ्गाय नमः. हिरण्याय नमः. हिरण्यलिङ्गाय नमः. सुवर्णाय नमः. सुवर्णलिङ्गाय नमः. दिव्याय नमः. दिव्यलिङ्गाय नमः. भवाय नमः. भवलिङ्गाय नमः. सर्वाय नमः. सर्वलिङ्गाय नमः. शिवाय नमः. शिवलिङ्गाय नमः. ज्वराय नमः. जललिङ्गाय नमः. आत्माय नमः. आत्मलिङ्गाय नमः. परमाय नमः. परमलिङ्गाय नमः. एतत् सोमस्य सूर्यस्य सर्वलिङ्गं स्थापयति पाणिमन्त्रं पवित्रम्. ओं नमो भगवते रुद्राय. मम ओं दक्षिणांगरुद्राय नमः. शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः. ओं भूर्भुवः स्वः. ओं सिं आपयतु मृच्छरं मृतं न आगन् वैवस्वतो नो अभयं कृणोतु पर्णं वनस्पतेर्वाभिनश्यीतागुं नयिस्यजितां नस्य चीपतिः. ओं नमो भगवते रुद्राय. सिं ओं पश्चिमांगरुद्राय नमः. वाहनं वृषणोय वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे मकारावकाराय नमो नमः. ओं भूर्भुवः स्वः. ओं वां प्राणानङ्ग्रन्थिरसिरुद्रो मा विशान्तकः तेनान्येनाप्यायस्व. नमो रुद्राय विष्णवे मृच्छिर्मे पाहि. ओं नमो भगवते रुद्राय. वां ओं उत्तरांगरुद्राय नमः. यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः. ओं भूर्भुवः स्वः. ओं यं यो रुद्रो अग्नौ योऽप्सुवोषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमोऽस्तु. ओं नमो भगवते रुद्राय. यं ओं ऊर्ध्वाङ्गरुद्राय नमः. ओं नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्. सम्मत्ताग्नितटिप्रदीप्तकनकप्रस्पद्धितेजो वयं गम्भीरध्वनिमिश्रितो अग्रदहन प्रोद्भासिताम्राधरम् गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम्. अतार्धेन्दुद्युतिलोलपिङ्गळजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं सुरिनः. ओं नमो भगवते रुद्राय. ओं नमः पूर्वमुखाय नमः. अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो
नमस्ते अस्तु रुद्ररूपेभ्यः कालभ्रभ्रमराञ्जनादितिनिभं यावृत्तपिङ्गेक्षणम् कर्णोद्भासितभोगिमस्तकमणिप्रोद्भिन्न दंष्ट्राङ्कुरम् सर्पप्रोतकपालशुक्तिसकलव्याकीर्णसच्चेखरम् वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्ग रौद्रं मुखम् ॐ नमो भगवते रुद्राय ॐ मं दक्षिणमुखाय नमः सज्जोजातं प्रपद्यामि सज्जोजाताय वै नमो नमः नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः कालेया जलचन्द्रकुन्दधवळङ्गोक्षीरभेन प्रभम् भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनम् ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपरैरभ्यर्चितं योगिभिः ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपरैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपरैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय ॐ सिं पश्चिममुखाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकराय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः गौरं कुङ्कुमपङ्किलं सुतिलकं या पाण्डुगण्डस्थलम् भ्रूविक्षेपकटाक्षवीक्षणरसत्संसक्तगङ्गोत्पलम् स्निग्धं बिम्बबलाधरप्रहसितं नीलालकालङ्कृतम् वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय ॐ वामोत्तरमुखाय नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर् ब्रह्मा शिवो मे अस्तु सदाशिवो व्यक्ताव्यक्तगुणेतरं शिवम् व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चभवेश्वरस्य वदनं मुखं व्याप्ति तेजोमयम् ॐ नमो भगवते रुद्राय ॐ यमोर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशनीलकण्ठस्तदोत्तरे ईशान्यां पातु मे सर्वः आग्नेयां पार्वतीपतिः नैऋत्यां पातु मे रुद्रः वायुव्यां नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः न्यासपूर्वकजपार्चनाभिषेकविधिं व्याख्यास्यामः ज्ञाते रुद्रस्य वा तनूरघोरा अपापकाशिनी नयानस्तनुवा शन्तमया गिरिशन्था विचाकसीः शिखायै नमः अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि तेषां सहस्रयोजने बधन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषां सहस्रयोजने बधन्वानि तन्मसि ललाटाय नमः अगुंसुचिषद्वसुरन्तरिक्षसद्धोता वेदिश अधिदुर्धुरोणसतुरुषध्वरसद्धृतसद्व्योमसद् अज्जाघोजार्तजाद्रिजार्तं बृहद् भ्रुवोर्मध्याय नमः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् नेत्राभ्यां नमः नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीभ्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च कर्णाभ्यां नमः कर्णाभ्यां
मानोभ्यां नमः मानस्थो केतने मानो आयुषि मानो घोषि मानो स्वेशिरीरिषः वीरान् मानो रुद्रभामितो वलीर्हविष्मन्तो नमसा विधीमते नासिकायै नमः अवदत्य धनुस्त्वगुं सहस्राक्षसिते शिधे निशीर्य शल्यानां मुखासिवो नः सुमना भव मुखाय नमः नीलग्रीवाश्यतिकण्ठाः सर्वाधक्षमाचराः तेषां सहस्रयोजनेव धन्वानि तन्मसि कण्ठाय नमः नीलग्रीवाश्यतिकण्ठा देवगुं रुद्रा उपसृताः तेषां सहस्रयोजनेव धन्वानि तन्मसि उपकण्ठाय नमः नमस्ते स्वायुधाय अनातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां दवधन्वने बाहुभ्यां नमः याते तन्मीढुष्टुमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्य मयश्मया परिभुजा उपबाहुभ्यां नमः ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः तेषां सहस्रयोजनेव धन्वानि तन्मसि हस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादिभवे भवस्वां भवोद्भवाय नमः अंगुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तज्जनेभ्यां नमः तज्जनेभ्यां नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवमेस्तु शिवा सदा शिवों कनिष्ठिकाभ्यां नमः नमो वक्कीर्केभ्यो देवानागं हृदयेभ्यो नमो विच्छीनकेभ्यो नमो विचिन्मत्केभ्यो नम अनिर्हतेभ्यो नम अमीवकेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः पृष्ठाय नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पते नमो नमो पुरुषेभ्यो ऋकेशेभ्यः पशूनां पतये नमो नमो विरूपे नमो गणेभ्यो गणपतिभ्यश्च वो नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः पार्श्वाभ्यां नमः पार्श्वाभ्यां नमः विद्यन्दरो कपर्दिनो विशल्यो बाणवाग्मुता अनेसन्नशेषव आभुरस्य निषङ्गरिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पत्रेकासीत् सदाधार पृथिवीं यामुते मां कस्मै देवाय हविषा विधेम नाभ्यै नमः मीडुष्टवशवतवः शिवो नः सुमना भव परमे वृक्ष आयुधं विधाय कृतिं वसान आचरपिनाकं विप्रदागहि कक्ष्यै नमः ये भूतानामधिपतियो विसिकासः कपर्दिनः ये अन्येषु विविद्यन्ते पात्रेषु भवतो जनान् विसिकासपबद्धनः कपर्दिनः तेषां सहस्रयोजनेव धन्वानि तन्मसि मकुह्याय नमः अपौपस्पृश्या ये अन्येषु विविद्यन्ते पात्रेषु भवतो जनान् तेषां सहस्रयोजनेव धन्वानि तन्मसि अण्डाभ्यां नमः अपौपस्पृश्या शशिराजातवेदाक्षरं परमं पदं
ज्ञानवेदानागुं शिरोत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सुवरो अपानाय नमः उपस्पृश्य मानो महान्तमतमानो अर्भकं मानवक्षन्तमतमानवुच्छिदं मानवधे पितरं मोदमातरं प्रियामानस्तनुवोरुद्रवीदिशः गुरुभ्यां नमः एष ते रुद्रभागस्तन्विशस्वते नावसेन परो मूयवतोऽतीहवततं वा पिनाकहस्ताकृतिवासाः जानुभ्यां नमः सगुं सृष्टजित्सोमपाबाहुषड्ढोद्धरन्वा प्रतिहिताभिरस्ता बृहस्पते परधीयारधेन रक्षोहमग्नमित्राग्निमपवादमानः जङ्घाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमोऽस्तु गुल्भाभ्यां नमः एवधां बदिरक्षय ऐलवृधाय व्युदः तेषां सहस्रयोजने धन्वानि तन्मसि आदाभ्यां नमः अज्यवोचदिवक्ता प्रथमो दैव्योऽभिषक् अहीगुश्च सर्वाण्यम्भयः सर्वांश्च यातु धान्यः कवचाय नमः नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो अहन्तेभ्यो अकरन्नमः तृतीयनेत्राभ्यां नमः प्रमुञ्च धन्वनस्त्वबुभयोरात्रियोज्यां यास्यते हस्तैषवः पराता भगवोऽवप एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषां सहस्रयोजने धन्वानि तन्मसि इति दिग्बन्धः ॐ नमो भगवते रुद्राय इति नमस्कारं न्यसेत् ॐ मूर्धे नमः ॐ नं नासिकायै नमः ॐ ललाटाय नमः ॐ वं मुखाय नमः ॐ गं कण्ठाय नमः ॐ वं हृदयाय नमः ॐ तीं दक्षिणहस्ताय नमः ॐ रुं वामहस्ताय नमः ॐ द्रां नाभ्यै नमः ॐ यं पादाभ्यां नमः सज्जो जातं प्रपज्यामि सज्जो जाताय वै नमो नमः भवे भवेनादिभवे भवस्वां भवोद्भवाय नमः ॐ द्वादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रबधनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुमध्यमाभ्यां नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्तुरुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु दासि ओम् मूर्धे नमः अस्य श्रीहंसगायत्री स्तोत्रमहं मन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यर्थे हंसगायत्री जपे विनियोगः हंसाम् अङ्गुष्ठाभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसूं मध्यमाभ्यां नमः हंसैं अनामिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसः करतलकरपृष्ठाभ्यां नमः ॐ हंसां हृदयाय नमः हंसीं सरसे स्वाहा हंसूं शिखायै वौषट् हंसैं कवचायुं हंसौं नेत्रत्रयायै वौषट् हंसः अस्त्राय भट् ॐ भूर्भुस्रोदिग्बन्धः ध्यानं गमागमस्तं गमनादिशून्यं छिद्रोपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपं
देहो देवालय प्रोक्तो जीवो देवः सनातनः यदे जज्ञान निर्माल्यं सोऽहं भावेन पूजेत् ओम हंस हंस परमहंस सोऽहं हंस सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् हंस हंस परमहंस सोऽहं हंस सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् हंस हंस परमहंस सोऽहं हंस सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् हंस हंसेति यो ब्रूयोन्नाम ब्रूयाद्धंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत् इन्द्रादीन् दिक्षुविन्यस्य ॐ भूर्भुवस्सुवः ॐ ॐ त्रातारमिन्द्रभवितारमिन्द्रं हवे हवे सूगुं सूरमिन्द्रम् भुवेन शुक्रं पुरोहोतमिन्द्रकं स्वस्ति नो मघवादात्विन्द्रः ॐ नमो भगवते रुद्राय ॐ ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः तन्नो अग्रे वरुणस्य विद्वान् देवस्य हेडो वयासि शिष्ठाः यजिष्ठो वन्यतमसोऽसु चानो विश्वाद्वेषांसि प्रमुमुध्यस्मत् ॐ नमो भगवते रुद्राय नम ॐ आग्नेय दिग्भागे आग्नये नमः ॐ भूर्भुवस्सुवः ॐ सुगन्नः पन्थामवयं कृणोतु यस्मिन् नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषा यजामा ॐ नमो भगवते रुद्राय ॐ ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवस्सुवः ॐ भम् असुन्नन्दमयजमानमिच्छस्तेनस्येत्यां तस्करस्यान्वेषि अन्यमस्मैश्च साधयेत्यान्न नमो देवदेवदेवमस्तु ॐ नमो भगवते रुद्राय भम् ॐ निरुतदिग्भागे निरुतये नमः ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः आहेडमानो वरुणेः भोज्जुरगुं समान आयुः प्रमोदीः ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वम् आनोनुयुद्भिस्सतिभिरद्गरगुं सहस्रणीभिरुपयाहि यज्ञम् वायो अस्मिन् हविषिमादयस्व यूयं पात स्वस्तभिः सधानः ॐ नमो भगवते रुद्राय वं ॐ वायुविदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ तें वयुगुं सोमव्रते तरोनीशनो मनस्तनूषु बिभ्रतः प्रजावन्तो सीमहि इन्द्राणि देवी सुभगा सुपत्नी ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं तमेशानं जगतस्तुषस्पतिं जीयन्धिन्मजे मामवसे हूमहे वयं पूषानो यथा वेदसामसद्वृदे रक्षिता वायुर्दब्धस्वस्तये ॐ नमो भगवते रुद्राय रुं ॐ ईशान्यदिग्भागे ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्राम् अस्मै रुद्रामेहना पर्वतासो वृत्रहत्ये परहूतौ सदोषा यस्यं सतौ यस्यं सते स्तवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिवी भवान्नुक्षरानिवेशनी यच्छानः शर्म यप्रसप्रधा शर्मसप्रधा ॐ नमो भगवते रुद्राय यं ॐ अधो दिग्भागे पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च वयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रभवितारमिन्द्रगुं हवे हवे सूगुं शूरमिन्द्रम् हुवेन शुक्रं पुरुहूतमिन्द्रगं
स्वस्ति नो भगवादात्विन्द्रः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च ॐ ललाटस्थाने पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च वयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च तन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयसिसीस्थाः यजिष्ठो वन्यतमसो शुचानो विश्वाद्वेषागुंसिपरो मध्यस्मत् ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ ॐ नेत्रयो स्थाने आग्नेय दिग्भागे अग्रये नमः अग्रये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च सुगन्धः पन्थामभयं कृणोतु यस्मिन् नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यसिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जाम ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च ॐ कर्मयो स्थाने दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च ॐ असन्वन्तमयज्वानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिच्च साधयितो न इत्या नमो देवि निरुद्धते तुभ्यमस्तु ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च ॐ मुखस्थाने निरुद्धदिग्भागे निरुद्धये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणां दमानस्तदाशास्ते यजमानो हविर्भिः आहेणमानो वर्णे भोज्यरगुं समानायुः प्रमोषीः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च ॐ गं बाहुस्थाने वरुणाय नमः पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च ॐ भूर्भुवस्सुः ॐ नमः शम्भवे ॐ नमः शम्भवे च वयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च नो नियुद्भिस्सतिभिर्वरगुं सहस्रणीभिरुपयाहि यज्ञं वायोऽस्मिन् हविषिमादयस्व यवायूयं वा तस्वस्तभिस्सधानः ॐ नमः शम्भवे च वयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च ॐ नासिकास्थाने वायुव्यदिग्भागे वायवे नमः ॐ भूर्भुवस्वः तेन ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च वैगुं सोमव्रते तव मनस्तनूषु बिर्व्रतः प्रजावन्तो सीमहि इन्द्राणि देवी सुभगा सुपत्नी ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च जठरस्थाने उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च ॐ तमेशानं जगतस्तस्तु षष्पतिं धियं जन्ममनसे हुमहे वयं वा पूया पूषानो यथा वेदसामसद्वृधे रक्षिता वायुर्दब्धस्तये ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च ॐ नाभिस्थाने ईशान्यदिग्भागे
ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रमेहा मिहनास् पर्वतासो रुद्रहत्ये भरहूतो सजोषाः यस्य सुतौ स्तुवते गाय वज्रेन्द्रज्येष्ठ अस्मा अस्या वज्रेन्द्रज्येष्ठास्मां भवन्तु देवाः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च द्रां ॐ मूर्धदिग्भागे मूर्ध्निस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ शोना पृथ्वी भवान् रुक्षरा निवेशिनी यच्छानः शर्मसप्रधा ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ यं पादस्थाने अधोदिग्भागे पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ मम विभूरसि प्रवाहणो रौद्रेणानीकेन पाहि माग्ने विप्रीमामाहिंसीः ॐ नमो भगवते रुद्राय ॐ शिखायै शिखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ मम वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि माग्ने विप्रीमामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ शिरसस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ इं स्वात्रोऽसि प्रचेता रौद्रेणानीकेन पाहि माग्ने विप्रीमामाहि गुंसीः ॐ नमो भगवते रुद्राय इं ॐ मूर्ध्निस्थाने आकाशाय नमः ॐ मूर्ध्निस्थाने शिवाय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ ईं तुथोऽसि विश्ववेदा रौद्रेणानीकेन पाहि माग्ने विप्रीमामाहि गुंसीः ॐ नमो भगवते रुद्राय ईं ॐ ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ उसिगसि कविरौद्रेणानीकेन पाहि माग्ने विप्रीमामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ नेत्रयोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ मंगारिरसि बंभारि रौद्रेणानीकेन पाहि माग्ने विप्रीमामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ कर्णयोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च ॐ रुं अवस्युरसि धुवस्वान् रौद्रेणानीकेन पाहि माग्ने विप्रीमामाहि गुंसीः ॐ नमो भगवते रुद्राय रुं ॐ मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ रूं सन्ध्योरसि मार्जालीयो रौद्रेणानीकेन पाहि माग्ने विप्रीमामाहि गुंसीः ॐ नमो भगवते रुद्राय रूं ॐ कण्ठयोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ लुं सम्राडसि कृशानो रौद्रेणानीकेन पाहि माग्ने विप्रीमामाहि गुंसीः
ओम नमो भगवते रुद्राय ओम लूं लूं ओम बाहुस्थाने रुद्राय नमः लूं ओम बाहुस्थाने रुद्राय नमः ओम भूर्भुवस्सुः नमः शम्भवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम लूं परिषद्योऽसि पवमानो रौद्रेणानीकेन पाहि माग्ने पिप्रविमाहि पुंसीः ओम नमो भगवते रुद्राय लूं ओम हृदयस्थाने रुद्राय नमः ओम भूर्भुवस्सुः नमः शम्भवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम यें प्रतक्वासिनभस्वान् रौद्रेणानीकेन पाहि माग्ने पिप्रेमाहि पुंसीः ओम नमो भगवते रुद्राय यें ओम नाभिस्थाने रुद्राय नमः असमृष्टों भूर्भुवस्सुः नमः शम्भवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि माग्ने पिप्रीमाहि पुंसीः ओम नमो भगवते रुद्राय ऐं ओम कटिस्थाने रुद्राय नमः ओम भूर्भुवस्सुः नमः शम्भवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम ओम रतधामासि सुवद्योतिरौद्रेणानीकेन पाहि माग्ने पिप्रेमाहि पुंसीः ओम नमो भगवते रुद्राय ओम ओम स्थाने रुद्राय नमः भूर्भुवस्सुः ओम नमः शम्भवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम ओम ब्रह्मज्योतिरसुवर्धामा रौद्रेणानीकेन पाहि माग्ने पिप्रेमाहि पुंसीः ओम नमो भगवते रुद्राय ओम ओम जानुस्थाने रुद्राय नमः जानुस्थाने रुद्राय नमः
भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवकराय च ॐ मम अजोऽस्येकपाद्रौद्रेण नीचेन पाहि माग्रे विप्रहि मामाहि पुंसीः ॐ नमो भगवते रुद्राय ॐ जङ्घयो स्थाने रुद्राय नमः ॐ जङ्घयो स्थाने रुद्राय नमः ॐ अहिरसि ॐ भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवकराय च ॐ अहः अहिरसि बुद्धियो रौद्रेण नीकेन पाहि माग्ने विप्रहि मामाहि पुंसि ॐ नमो भगवते रुद्राय अह ॐ पादयो स्थाने रुद्राय नमः त्वगस्तिगतैः सरसे वीडुष्टुमायतव्यसे वोचेमसन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनस्य वसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरुस्ताद्विषीमतः सुरुचो वेनावः समुद्रिया उपया अस्य विश्वा विष्ठाः सतश्च योनिमसतश्च विवस्तन्मे मनस्य वसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकैद्राजा जगतो बभूव य ईशे अस्य द्विपदश्च दुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनस्य वसङ्कल्पमस्तु येयात्मदावरयादस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतम् यस्य मृत्युः कस्मै देवाय हविषा विधेम तस्मै तन्मे मनस्य वसङ्कल्पमस्तु गन्धद्वारान्तरादर्शान्नित्यपुष्टान्तरीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् तन्मे मनस्य वसङ्कल्पमस्तु यो रुद्रो अग्रयोत्सयोषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमोऽस्तु तन्मे मनस्य वसङ्कल्पमस्तु नवकञ्चमकं चैव पुरुषसूक्तं च यद्विदुः महादेवेन तद्विजं तन्मे मनस्य वसङ्कल्पमस्तु यैदगुं समसङ्कल्पकं सदाध्यायन्ते ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनस्य वसङ्कल्पमस्तु शिवसङ्कल्पकं हृदयाय नमः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अच्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्यैशानः यदन्नेनातिरोहति एतावानस्य महिमातो ध्यायागुंश्च पुरुषः पादोऽस्यादिस्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्धवदैः पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वव्यक्रामत् शासनानशनेऽभि तस्माद्विराडजायत विराजोऽधिपुरुषः स जातो चरिच्यता पश्चात् भूमिमथो पुनः यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तोऽस्यासीदाज्यम् ग्रीष्मयुद्धशरद्दविः सप्तास्यासन् स्मरिदयः त्रिसप्तः सविधकृताः देवादिज्यज्ञं तन्वानाः अभद्रपुरुषं पशुं तद्यज्ञं बर्हिषु प्रोक्षन् पुरुषं जातवग्रतः जहनदेवायजन्दसाध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः संवृतं पुरुषदाज्यं पशुगस्थागश्चक्रे वायव्यान्नो आरण्याग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जिग्गिरे छन्दागुंसि जग्गिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वाजायन्त एके चोभयादतः गावोह जग्गिरे तस्माज्जाता जावयः यत्पुरुषं यदकल्पयन् मुखं किमस्य कौ बाहु कापूरुपादा उच्यते ब्राह्मणस्य मुखमान्
यस्येद्वैश्यः पद्भ्यागुं शूद्रो जायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखारिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीष्णोद्यौ समवर्तत पश्चाद्भूमिमथो पुरः पश्चाद्भूमि दिशश्रोत्रात् तथा लोकागुं कल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु मारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते धाता पुरस्ताद्यमुदा जहारा शक्रप्रविद्वान् प्रजशत्सदस्रः तमेवं विद्वानमुदय भवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवात्तानि धर्माणि प्रथमान्यासन्ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः पुरुषसूक्तगुं सरसे स्वाहा अद्य सम्भूत पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताभि तस्य त्वष्टा विदधरूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्षं तपसः परस्तात् तमेवं विद्वानमृतय भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भेऽन्तः अजायमानो बहुधा जायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां परमिच्छन्ति वेदसः यो देवेभ्याधपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातं नमो ऋचाय ब्राह्मणे ऋचं ब्राह्मण्यनयन्तः देवाग्रे तद्ब्रुवं यस्वैनं ब्राह्मणो विद्यात् तस्य देवासन्नसे ह्रीश्चते लक्ष्मीश्च पत्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनौ यात्तमिष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा उत्तरनारायणगुं शिखायैव विंशत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विद्येयं गामस्वं पुरुषाणाम् अस्य पूर्वामृतमध्याम् हस्तिनाथप्रबोधिनीं श्रियं देवीमुपवे श्रीर्मा देवेद्विषतां कांसो अस्मितां हिरण्यप्राकारा आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वे श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रीं लोके देवदुष्टावतारां तां पद्मिनीं चरणमहं प्रपद्ये अलक्ष्मीर्मे तां तां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदविल्लः तस्य फलानि तपसानुदन्तु आयान्तरायाश्च बाह्या लक्ष्मीः उभयितुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामरान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसवृद्धिं च सर्वान्निन्दुदमे गृहात् गन्धद्वारान्दरादर्शान् नित्यपुष्टान् करिष्णीम् ईश्वरेदुं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममापूतिं वाचस्य च वशीमहि पशूनां लोकमन्नस्य मैस्त्री श्रेतां यशः कद्दमेन प्रजाभूता मयि सम्भव कद्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्रीतवसमे गृहे निजदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं वृष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्रां यत्करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः कामाः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गामोदास्योत्वान्निन्देन पुरुषाणं यस्य चित् प्रेतो भूत्वा जुयादाद्यमन्महम् श्रियः पद्यते सत्यं च श्रीकामः सर्तञ्जपे पद्मानने पद्मभूतु पद्माक्षी पद्मसम्भवे त्वमां भजस्व पद्माक्षी येन सौख्यं प्रभाव्यम् अश्वदायी गोदायी धनधायी महाधने धनं मे निष्ठां देवी सर्वकामांश्च देहि मे पुत्रपौत्रधनं धान्यमस्य स्वादिगवेर्थं प्रजानां भवसि माता युष्मन्तं करोतु मां
धनमग्रे धनं वायु धनं सूर्यो धनमसो धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तु ते वैनते सोमं पिबतो पुत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च वात्सर्यं न लोभो नाशुभामतिः भवन्तः कृतपुण्यानां भक्तानां श्रीसूक्तञ्जपेत् सदा वर्षन्तु ते विभावऋतुवोऽभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषोजैः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पालपद्मं मयि सन्निधत्स्व या सा पद्मासनस्थावृतकटकटे पद्मपत्रायताक्षी गम्भीरावर्तनाधिस्तनभरणपिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणगणैः स्थापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम सुदूरे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकयुगदीपाङ्कुरां श्रीमन्मन्दकटाक्षरब्धविभवद्ब्रह्मेन्द्र गङ्गाधरां तां त्रैलोक्यकुटुम्बिनीं सरसिजां नन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीं सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपाशभीतिमुद्रां करैर्वन्तीं कमलासनस्थां वरार्ककोटिप्रतिभां त्रिनेत्रां गजेहमाद्यां दिवदेश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते सरसितनिलये सरोजहस्ते धवलतरां शब्दगन्धमाय शोभे भगवतेर्वल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णोप्रियसखीं देवीं नमामच्युतवल्लभाम् ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो प्रचोदयात् श्रीवत्सस्य मानुष्यमारोग्य भाविदात्मनुमानं मयीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ममरोगादिदारिद्र्यपापक्षुतपमृत्यवः भयशोकमनस्तापानश्यन्तु मम सर्वदा श्रिये जातश्रिय अनिर्याय श्रियं वयो जनितृभ्यो दधातु श्रियं मसाना अमृतत्वमायन् भजन्ति सद्यः सविता विदद्युं श्रेयैवैनं तच्छ्रियमाददाति सन्ततमृचावशकृत्यं सद्भक्तं सन्धीयते प्रजया पशुभिः एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ शान्तिः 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 आशिष्य शानो ऋषभो नयत्नो धनागनश्चोभनश्च शरीराम् सङ्क्रन्दनो निविषये कबीरस्य तनुं हसेना अजयात् साकमिन्द्रः सङ्क्रन्दनेन विषाणा जिष्णुना युत्कारेण निश्चवराण नदनेन दर्विन्द्रेण जेतत्तत्सहत्वम् अयुधो असत्सहत्वं युधो हरनिषुहस्तेन वृष्टा सनिषुहस्तैर्निषन्निभिर्वसी सद्ग स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपा बाहुषद्भोद्भदन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीयारथेन रक्षोः मित्रामपभादमानाः प्रभञ्जन्सेनाः प्रमृणो युधा जयन्नस्माकमेध्यविता प्रधानान् गोत्रविदं गोविदं वज्रबाहुं जयन्त अज्वा प्रमृणन्तमोजसा विभगुं सजाता अनुवीरयद्धमेन्द्रगुं सखायो अनुसगुं प्रभद्वं बलविज्ञाय सविदः अब्रवीरः सहस्वान् वाजी सह मानवुग्रः अभिवीरो अभिसत्त्वासहो गाजैत्रमिन्द्रधवाधिष्ठगोवित् अभिगोत्राणि सहसा गाहमानो दायो वीरशतमन्युरिन्द्रः द्युश्चवनः प्रतनाषाढयुध्योऽस्माकम् सेवा अवन्तु प्रयुत्सु इन्द्रसान्नेता बृहस्पतिरत्यक्षिणा दक्षिणा बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः देवसेनानामभिवन्द्यतीनां जयन्तीनां मरुतो यन्तग्रे इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतां शब्दमुग्रः महास्य मनसां भुवनक्षवाः
भवेषु भजेष्वस्माकं या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भावन्त्वस्मां देवा अवताहवेषु उद्धर्षय भगवन्नायुधान् युद्धस्वानां मामकानां महागुंसि उद्वुत्रहान् वाजिनान् युद्धराणान् जयतामेतु घोषः उपप्रेतजया धनरस्थिरावद्धा स्वस्वाहा वस्वं स्थिरावस्पम् आर्तो बाहवः इन्द्रो न शर्म यच्छत्वना दृश्या यथा सथा अपवृष्टा अवसृष्टा परावता परावरसरव्ये ब्रह्मसंसिता स्प्रश अम्मा कंचनोच्चषः मर्माणिते वर्मभिश्चार्यामिस्तोमस्तारायामते नाभिवस्तापुरोपरियो वरिवस्ते स्मिजयन्तन्ता मरुमदन्तु देवाः यत्र बाणाः सन्तु प्राणः सम्मतन्त कुमाराभिषिखायव इन्द्रोनस्तत्र वृत्रः विश्वः शर्मयच्छतु असुराजमानतरधस्याप्रतिरधायत यद प्रतिरदन्नितियो होता स्वाहा प्रत्येवतेन यजमानो भ्रातृव्याञ्जत्य यज्जथोर्मनभिजितमे नाभिजेति सत्यं भवति दशाक्षरा विराट् विराजे मौलोकौ विद्युतामयोर्मोखयोर्विद्युत्या अथो दशाक्षरा विराडस्तं विराट् विराज्ये नानाद्ये वृत्तिस्तृत्या स दिग्धवा स दिवशा अन्तरिक्षमन्तरिक्षमवीग्न अवेमवाग्नेन्द्रे आशुशिशानो प्रतिगमजायुम् यतिपूरुषमेकगपालान्यर्वपत्नेर्होतानि विश सादायजीया अजस्रमिन्धानये वञ्जरते स्वाधीः शुचि पावकवन्योऽग्ने एनञ्जरते स्वाधीः शुचि पावकवन्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः शुचिः पावकवन्योऽग्रे बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मऊर्ध्यावद्यौ दुर्मर्षमः यश्रिये रुचानः अग्निरमृतो अभवद्वा याभिर्यदेनन्द्यौरजनयत्सुरेताः आयदेशे नृत्यमनुपतिं तेजानक्षुचिरेतो निषिक्तन्यौरभीके अग्निश्चद्दनमनवद्यं युवानगुं स्वादियं जनयत्सूदयच्च स तेजीय साम सतेजीयसा मनसा स्त्रोत उत शिक्षस्वतस्य शिक्षोः अग्निरायो नृशमस्य नृतमस्य प्रभूतौ भूयामते भूयामते सुष्ठुतयश्च वस्वः अग्ने वर्णहन्त मावरद्युम्नस्य प्रासहारयिन् विश्वायश्च नीरभ्यासावाजेषु सासहत् तमग्ने प्रतवासवासः वासः भूम्रयुगुं सहस्व आभर त्वगं हिरण्यो हिमस्तिसत्यो अद्भुतो दाता वाजस्य गोमदः उच्छान्नाय वसान्नाय सोमपृष्ठाय वेदे वेदसे
सोमर्विधेयाग्रमाग्रये पद्माहिस्नो अस्यत्म सद्वाचक्रे अग्रिर्यनुषाद्यान्नम् सत्त्वन्नवूर्जसरवूर्जम् दाराजेन जेरवृके क्षेष्यन्तः अग्नायागुंषि पवस आसुवोज्यमिषन्नः आरे बाधा आबाधस्वदुच्छुनाम् अग्ने पवस्वस्वस्मे वक्षस्वीर्यम् ददत्सोषकं रयिं मयि अग्ने पावकरोचिषा मन्द्रया देवजिह्वया अदेवान् पच्यच्छि च नमः पावक सनः पावकदीदिवोऽग्ने देवागुम् यावः उभयञ्जकं हविश्चनः अग्रे शुचिर्वततमः शुचिर्विप्रः शुचिर्कविः शुचिरोचताभूतः उदग्रौ शुचयस्तव शुक्रा भ्राजन्तैरते तव ज्योतिगं रयिं मयि ददयज्योतिगं शर्चयः त्वमग्ने रुद्रोऽसुरो महोदिवः रघुं शर्धो मारुतं वक्षयीशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं वा भूतं पूषा विदतपासि नुत्मना देवादेवेषु श्रेयध्वं प्रथमाद्वितीयेषु श्रेयध्वं द्वितीयास्तृतीयेषु श्रेयध्वं तृतीयाश्चतुर्थेषु श्रेयध्वं चतुर्धा पञ्चमेषु श्रेयध्वं पञ्चमा षष्ठेषु श्रेयध्वं षष्ठा सप्तमेषु श्रेयध्वं सप्तमा अष्टमेषु श्रेयध्वं अष्टमा नवमेषु श्रेयध्वं नवमा दशमेषु श्रेयध्वं दशमा एकादशेषु श्रेयध्वं एकादश द्वादशेषु श्रेयध्वं द्वादशास्त्रयोदशेषु श्रेयध्वं त्रयोदशाश्चतुर्दशेषु श्रेयध्वं चतुर्दशां पञ्चदशेषु श्रेयध्वं पञ्चदशा षोडशेषु श्रेयध्वं षोडशा सप्तदशेषु श्रेयध्वं सप्तदशा अष्टादशेषु श्रेयध्वं अष्टादशा एकान्नविंशेषु श्रेयध्वं एकान्नविंशा विंशेषु श्रेयध्वं विंशा एकविंशेषु श्रेयध्वं एकविंशा द्वाविंशेषु श्रेयध्वं द्वाविंशास्त्रयोविंशेषु श्रेयध्वं त्रयोविंशाश्चतुर्विंशेषु श्रेयध्वं चतुर्विंशा पञ्चविंशेषु श्रेयध्वं पञ्चविंशा षड्विंशेषु श्रेयध्वं षड्विंशा सप्तविंशेषु श्रेयध्वं सप्तविंशा अष्टाविंशेषु श्रेयध्वं अष्टाविंशा एकान्नत्रिविंशेषु श्रेयध्वं एकान्नत्रिविंशा त्रिविंशेषु श्रेयध्वं त्रिविंशा एकत्रिविंशेषु श्रेयध्वं एकत्रिविंशा द्वात्रिविंशेषु श्रेयध्वं द्वात्रिविंशास्त्रयस्त्रिविंशेषु श्रेयध्वं देवास्त्रिरेकादशस्ता दशास्त्रित्रियायस्त्रिगुंशाः उत्तरे भवत उत्तर उत्पान्न उत्तरवत्त्वा सत्त्वानः यः काम इदं जुहोमि तन्मे समृद्ध्यताम् वयुगुंस्यामपतयोरयीणां भूर्भुवस्वः ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रयविच्चस्ग्राय भटो ॐ भूर्भुवस्रोमिति दिग्बन्धः अथ पञ्चगुं सज्जज्ञपेत् सज्जो जातं प्रपद्यामि सज्जो जाताय वै नमो नमः भवे भवेनातिभवे भवस्वां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्तुरुतरूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवमेऽस्तु सदा शिवोम् हिरण्यगर्भः समवर्तताग्रे अष्टाङ्गं प्रणम्य हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेकासीत् सदा धारपृथिवीं यामुते मां कस्मै देवाय विशा विधेमा पुरसा नमः अక్కడ अरेंज చేసి 5 నిమిషాలు
शिरसा नमः